ನಾರಾಯಣ ಅಖಿಲ ಗುರೋ ಭಗವನ್ ನಮಸ್ತೆ. ನಮಸ್ತೆ. ದಶಕಂ 7 ಬ್ರಹ್ಮಣ ತಪಃ ವೈಕುಂಠ ದರ್ಶನಂ ಚ. ಏವಂ ದೇವ ಚತುರ್ದಶಾತ್ಮಕ ಜಗತ್ एवं देव चतुर्दशात्मक जगत् ರೂಪೇಣ ಜಾತಃ ಪುನಃ रूपेण जातः पुनः ಏವಂ ದೇವ ಚತುರ್ದಶಾತ್ಮಕ ಜಗತ್ एवं देव चतुर्दशात्मक जगत् ರೂಪೇಣ ಜಾತಃ ಪುನಃ रूपेण जातः पुनः ತಸ್ಯೋರ್ಧ್ವಂ ಖಲು ಸತ್ಯಲೋಕನಿಲಯೇ तस्योर्ध्वं खलु सत्यलोकनिलये ಜಾತೋಸಿ ಧಾತಾ ಸ್ವಯಂ जातोऽसि दाता स्वयं ತಸ್ಯೋರ್ಧ್ವಂ ಖಲು ಸತ್ಯಲೋಕನಿಲಯೇ तस्योर्ध्वं खलु सत्यलोकनिलये ಜಾತೋಸಿ ಧಾತಾ ಸ್ವಯಂ जातोऽसि दाता स्वयं ಯಂ ಸಂಶಂತಿ ಹಿರಣ್ಯಗರ್ಭಮಖಿಲ यं शंसन्ति हिरण्यगर्भमखिल ತ್ರೈಲೋಕ್ಯಜೀವಾತ್ಮಕಂ त्रैलोक्यजीवात्मकम् ಯಂ ಶಂಶಂತಿ ಹಿರಣ್ಯಗರ್ಭಮಖಿಲ यं शंसन्ति हिरण्यगर्भमखिल ತ್ರೈಲೋಕ್ಯಜೀವಾತ್ಮಕಂ त्रैलोक्यजीवात्मकम् ಯೋ ಭೂತ್ಸ್ಫೀತರಜೋ ವಿಕಾರ ವಿಕಸನ್ यो भूत्स्फीतरजो विगारविकसन् ಆನಾಸಿ ಸೃಕ್ಷಾರಸಃ आनासृक्षारसः ಯೋ ಭೂತ್ಸ್ಫೀತರಜೋ ವಿಕಾರ ವಿಕಸನ್ यो भूत्स्फीतरजो विगारविकसन् ನಾನಾಸಿ ಸೃಕ್ಷಾರಸಃ नानासृक्षारसः ಏವಂ ದೇವ ಚತುರ್ದಶಾತ್ಮಕ ಜಗದ್ರೂಪೇಣ ಜಾತಃ ಪುನಃ एवं देव चतुर्दशात्मक जगत् रूपेण जाता पुनः ತಸ್ಯೋರ್ಧ್ವಂ ಖಲು ಸತ್ಯಲೋಕನಿಲಯೇ ಜಾತೋಸಿ ಧಾತಾ ಸ್ವಯಂ तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि दाता स्वयं ಯಂ ಶಂಸಂತಿ ಹಿರಣ್ಯಗರ್ಭಮಖಿಲ ತ್ರೈಲೋಕ್ಯಜೀವಾತ್ಮಕಂ यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकम् ಯೋ ಭೂತ್ಸ್ಫೀತರಜೋ ವಿಕಾರ ವಿಕಸನ್ನಾನಾಸಿ ಸೃಕ್ಷಾರಸಃ यो भूत्स्फीतरजो विकारविकसन् नानाशुक्षारसः ಏವಂ ದೇವ ಚತುರ್ದಶಾತ್ಮಕ ಜಗದ್ರೂಪೇಣ ಜಾತಃ ಪುನಃ ತಸ್ಯೋರ್ಧ್ವಂ ಖಲು ಸತ್ಯಲೋಕನಿಲಯೇ ಜಾತೋಸಿ ಧಾತಾ ಸ್ವಯಂ ಯಂ ಶಂಸಂತಿ ಹಿರಣ್ಯಗರ್ಭಮಖಿಲ ತ್ರೈಲೋಕ್ಯಜೀವಾತ್ಮಕಂ ಯೋ ಭೂತ್ಸ್ಫೀತರಜೋ ವಿಕಾರ ವಿಕಸನ್ ನಾನಾಸಿ ಸೃಕ್ಷಾರಸಃ ಸೋಯಂ ವಿಶ್ವವಿಸರ್ಗದತ್ತ ಹೃದಯಃ सोऽयं विश्वविसर्गतत्तहृदयः ಸಂಪಶ್ಯಮಾನ ಸ್ವಯಂ सम्पश्यमानस्वयं ಸೋಯಂ ವಿಶ್ವವಿಸರ್ಗದತ್ತ ಹೃದಯಃ सोऽयं विश्वविसर्गदत्तहृदयः
सम्पश्यमानः स्वयम् सम्पश्यमानः स्वयम् बोधं कल्वनवाप्य विश्वविषयम् बोधं कल्वनवाप्य विश्वविषयम् चिन्ताकुलस्तस्थिवान् चिन्ताकुलस्तस्तिवान् बोधं कल्वनवाप्य विश्वविषयम् बोधं कल्वनवाप्य विश्वविषयम् चिन्ताकुलस्तस्थिवान् चिन्ताकुलस्तस्तिवान् तावत्त्वं जगतापते तपतपेत् तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीम् एवं हि वैहायसीम् तावत्त्वं जगतां पते तपतपेत् तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीम् एवं हि वैहायसीम् वाणीमेनमशिश्रवश्रुतिसुखाम् वाणी मे नमशिश्रवश्रुतिसुखाम् कुर्वंस्तपः प्रेरणाम् कुर्वं स्तपप्रेरणाम् वाणीमेनमशिश्रवश्रुतिसुखाम् वाणी मे नमशिश्रवश्रुतिसुखाम् कुर्वंस्तपः प्रेरणाम् कुर्वं स्तपः प्रेरणाम् सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयम् सोऽयं विश्वविसर्गतत्तहृदय सम्पश्यमानः स्वयम् बोधं कल्वनवाप्य विश्वविषयम् चिन्ताकुलस्तस्थिवान् बोधं कल्वनवाप्य विश्वविषयम् चिन्ताकुलस्तस्तिवान् तावत्त्वं जगतापते तपतपेत्येवं हि वैहायसीम् तावत्त्वं जगतां पते तपतपेत् एवं हि वैहायसीम् वाणीमेनमशिश्रवश्रुतिसुखाम् कुर्वंस्तपः प्रेरणाम् वाणी मे नमशिश्रवश्रुतिसुखाम् कुर्वं स्तपप्रेरणाम् सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयम् बोधं कल्वनवाप्य विश्वविषयम् चिन्ताकुलस्तस्थिवान् तावत्त्वं जगतां पते तपतपेत्येवं हि वैहायसीम् वाणीमेनमशिश्रवश्रुतिसुखाम् कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत्पुमानिति जला कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले पूर्णे जगन्मण्डले कोऽसौ मामवदत्पुमानिति जला कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले पूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता दिक्षुद्वीक्ष्य किमप्यनीक्षितवदा वाक्यार्थमुत्पश्यता
वाक्यार्थमुत्पश्यता दिक्षु द्वीक्ष्य किमप्यनीक्षितवता दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमात्ततपसा दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तेन त्वमाराधितः दिव्यं वर्षसहस्रमात्ततपसा दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयम् तस्मै दर्शितवानसि स्वनिलयम् वैकुण्ठमेकाद्भुतम् वैकुण्ठमेकाद्भुतम् तस्मै दर्शितवानसि स्वनिलयम् तस्मै दर्शितवानसि स्वनिलयम् वैकुण्ठमेकाद्भुतम् वैकुण्ठमेकाद्भुतम् कोऽसौ मामवदत्पुमानिति जला पूर्णे जगन्मण्डले कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पास्यता दिव्यं वर्षसहस्रमाततपसा तेन त्वमाराधितः दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयम् वैकुण्ठमेकाद्भुतम् तस्मै दर्शितवानसि स्वनिलयम् वैकुण्ठमेकाद्भुतम् कोऽसौ मामवदत्पुमानिति जला पूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं वर्षसहस्रमाततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयम् वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः भाते जगद्भ्यो बहिः माया यत्र कदापि नो विकुरुते माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः भाते जगद्भ्यो बहिः शोकक्रोधविमोह साध्वसमुखा शोकक्रोधविमोह सात्वसमुखा भावास्तु दूरङ्गताः भावास्तु दूरं गदाः शोकक्रोधविमोह साध्वसमुखा शोकक्रोधविमोह सात्वसमुखा भावास्तु दूरङ्गताः भावास्तु दूरं गदाः
सान्द्रानन्दजरी च यत्र परम सान्द्रानन्दजरी च यत्र परम ज्योतिः प्रकाशात्मके ज्योतिप्रकाशात्मके सान्द्रानन्दझरी च यत्र परम सान्द्रानन्दजरी च यत्र परम ज्योतिः प्रकाशात्मके ज्योतिप्रकाशात्मके तत्ते धाम विभावितं विजयते तत्ते तामविभावितं विजयते वैकुण्ठरूपं विभो वैकुण्ठरूपं विभो तत्ते धाम विभावितं विजयते तत्ते दामविभावितं विजयते वैकुण्ठरूपं विभो वैकुण्ठरूपं विभो माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः शोकक्रोधविमोहसात्वसमुखा भावास्तु दूरं गदाः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके सान्द्रानन्दजरी च यत्र परम ज्योतिप्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो तत्ते तामविभावितं विजयते वैकुण्ठरूपं विभो माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणि यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदातत्विषो श्यामावदादद्विषो यस्मिन्नाम चतुर्भुजा हरिमणि यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदातत्विषो श्यामावदादद्विषो नानाभूषणरत्नदीपितदिशो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः राजद्विमानालयाः नानाभूषणरत्नदीपितदिशो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा भक्तिप्राप्त तदा विदोन्नतपदा दीव्यन्ति दिव्या जनाः दीव्यन्ति दिव्या जनाः भक्तिप्राप्त तथा विधोन्नतपदा भक्तिप्राप्त तदा विदोन्नतपदा
दीव्यन्ति दिव्या जनाः दिव्यन्ति दिव्या जनाः तत्ते धाम निरस्तसर्वशमलम् तत्ते तामनिरस्तसर्वशमलम् वैकुण्ठरूपं जयेत् वैकुण्ठरूपं जयेत् तत्ते धाम निरस्तसर्वशमलम् तत्ते तामनिरस्त सर्वशमलम् वैकुण्ठरूपं जयेत् वैकुण्ठरूपं जयेत् यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदातत्विषो यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावता तत्विशो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः नानाभूषणरत्नदीपितदिशो राजद्विमानालया भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः भक्तिप्राप्त तदा विदोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्तसर्वशमलम् वैकुण्ठरूपं जयेत् तत्ते तामनिरस्तसर्वशमलं वैकुण्ठरूपं जयेत् यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावदातत्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्तसर्वशमलम् वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विद्युल्लतातुल्यया नानादिव्यवधूजनैरभिवृता नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विद्युल्लतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विश्वोन्मादनहृद्यगात्रलदया विद्योतिता शान्तरा विद्योदिता शान्तरा विश्वोन्मादनहृद्यगात्रलतया विश्वोन्मादनहृद्यगात्रलदया विद्योतिता शान्तरा विद्योदिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल् त्वत्पादाम्बुजशौरभैककुतुकाल् लक्ष्मी स्वयं लक्ष्यते लक्ष्मी स्वयं लक्ष्यते त्वत्पादाम्बुजसौरभैककुतुकाल् त्वत्पादाम्बुजशौरभैककुतुकाल् लक्ष्मी स्वयं लक्ष्यते लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवा यस्मिन् विस्मयनीय दिव्यविभवा तत्ते पदं देहि मे
तत्ते पदं देहि मे यस्मिन् विस्मयनीय दिव्यविभवा यस्मिन् विस्मयनीय दिव्यविभवा तत्ते पदं देहि मे तत्ते पदं देहि मे नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा विश्वोन्मादनहृद्यगात्रलदया विद्योदिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते त्वत्पादाम्बुजशौरभैककुतुकाल् लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवा तत्ते पदं देहि मे यस्मिन् विस्मयनीय दिव्यविभवा तत्ते पदं देहि मे नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवा तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाद्यासितम् रत्नासनाद्यास्थितम् तत्रैवं प्रतिदर्शिते निजपदे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाद्यासितम् रत्नासनाद्यास्थितम् भास्वत्कोटिलसत्किरीटकटकात् भास्वत्कोटिलसत्किरीटकटकात् या कल्पदी प्राकृती या कल्पदी प्राकृती भास्वत्कोटिलसत्किरीटकटकात् भास्वत्कोटिलसत्किरीटकटकात् या कल्पदी प्राकृती या कल्पदी प्राकृती श्रीवत्साङ्कितमातकौस्तुभमणि श्रीवत्साङ्गितमातकौस्तुभमणि छायारुणं कारणम् छायारुणं कारणम् श्रीवत्साङ्कितमातकौस्तुभमणि श्रीवत्साङ्गितमातकौस्तुभमणि छायारुणं कारणम् छायारुणं कारणम् विश्वेषां तव रूपमैक्षत विधिः विश्वेषां तव रूपमैक्षदविधिः तत्ते विभो भातु मे तत्ते विभो भातु मे विश्वेषां तव रूपमैक्षत विधिः विश्वेषां तव रूपमैक्षदविधिः तत्ते विभो भातु मे तत्ते विभो भातु मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितम् तत्रैवं प्रतिदर्शिते निजपदे
रत्नासनाद्यास्थितम् भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदी प्राकृती भास्वत्कोटिलसत्किरीटकटकात् या कल्पदी प्राकृती श्रीवत्साङ्कितमातकौस्तुभमणिच्छायारुणं कारणम् श्रीवत्साङ्गितमात्तकौस्तुभमणि छायारुणं कारणम् विश्वेषां तव रूपमैक्षत विधिस्तत्ते विभो भातु मे विश्वेषां तव रूपमैक्षदविधिस्तत्ते विभो पातु मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाद्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदी प्राकृती श्रीवत्साङ्कितमातकौस्तुभमणिच्छायारुणं कारणम् विश्वेषां तव रूपमैक्षत विधिः तत्ते विभो भातु मे कालाम्बोधकलाय कोमलरुचि कालाम्बोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् चक्रेण चक्रं दिशाम् कालाम्बोधकलाय कोमलरुचि कालाम्बोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसित आवृण्वान उदारमन्दहसित स्यन्दप्रसन्नाननम् यन्दप्रसन्नाननम् आवृण्वानमुदारमन्दहसित आवृण्वान मन्द हसित स्यन्दप्रसन्नाननम् यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर राजकम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् श्रीमद्भुजामण्डलम् राजत्कम्बुगदारि पङ्कजधर राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरं वपुस्तव विभो प्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् मद्रोगमुद्वासयेत् स्रष्टुस्तुष्टिकरं वपुस्तव विभो प्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् मद्रोगमुद्वासयेत् कालाम्बोधकलाय कोमलरुचि चक्रेण चक्रं दिशाम् कालाम्बोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसित स्यन्दप्रसन्नाननम् आवृण्वानमुदारमन्दमसित स्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरं वपुस्तव विभो
मद्रोगमुद्वासयेत् प्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् कालाम्बोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संभृतसम्भ्रमः कमलभूस् दृष्ट्वा सम्पृतसम्भ्रम कमलभूस् त्वत्पादपाथोरुहे त्वत्पादपादोरुहे दृष्ट्वा संभृतसम्भ्रमः कमलभूस् दृष्ट्वा सम्पृतसम्भ्रम कमलभूस् त्वत्पादपाथोरुहे त्वत्पादपादोरुहे हर्षावेशवशं वदो निपतितः हर्षावेशवसंवतो निबतितः प्रीत्या कृतार्थी भवन् प्रीत्या कृतार्थी भवन् हर्षावेशवशं वदो निपतितः हर्षावेशवशं वदो निबदितः प्रीत्या कृतार्थी भवन् प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो जानास्येव मनीक्षितं मम विभो ज्ञानं तदापादय ज्ञानं तदापादय जानास्येव मनीषितं मम विभो जानास्येव मनीक्षितं मम विभो ज्ञानं तदापादय ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमेत् द्वैताद्वैतभवत्स्वरूप परमेत् याचष्टतं त्वां भजे याचष्टतं त्वां भजे द्वैताद्वैतभवत्स्वरूपपरमेत् द्वैताद्वैतभवत्स्वरूप परमेत् याचष्टतं त्वां भजे याचष्टतं त्वां भजे दृष्ट्वा संभृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे दृष्ट्वा सम्प्रम कमलभूस् त्वत्पादपादोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् हर्षावेशवशं वतो निबदितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदापादय ज्ञानास्येव मनीक्षितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमेत्याचष्टतं त्वां भजे द्वैताद्वैत भवत्स्वरूप परमेत् याचष्टतं त्वां भजे दृष्ट्वा संभृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमेत्
याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतम् आताम्रे चरणे विनम्रमतते तम् हस्तेन हस्ते स्पृशन् हस्तेन हस्ते स्पृशन् आताम्रे चरणे विनम्रमथतम् आताम्रे चरणे विनम्रमततम् हस्तेन हस्ते स्पृशन् हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बोधस्ते बविता न सर्गविधिभिः बन्धोऽपि सञ्जायते बन्धोऽपि सञ्जायते बोधस्ते भविता न सर्गविधिभिः बोधस्ते बविता न सर्गविधिभिः बन्धोऽपि सञ्जायते बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितराम् इत्याभाष्यगिरं प्रतोष्य नितराम् तच्चित्तगूढस्वयम् तच्चित्तगूढस्वयम् इत्याभाष्य गिरं प्रतोष्य नितराम् इत्याभाष्यगिरं प्रतोष्य नितराम् तच्चित्तगूढस्वयम् तच्चित्तगूढस्वयम् सृष्टौ तं समुदैरयः स भगवन् दृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लाघता आसयोल्लागताम् सृष्टौ तं समुदैरयः स भगवन् सृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लाघता उल्लासयोल्लागताम् आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् आताम्रे चरणे विनम्रमततम् हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयम् इत्याभाष्यगिरं प्रतोष्य नितरां तच्चित्तगूढस्वयम् सृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लाघता दृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लागताम् आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयम् सृष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लाघता सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्री गुरुवायूरप्पाचरणं नारायण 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 नारायण
ನಾರಾಯಣ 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 ಓಂ